ॐ श्री परमात्मने नमः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे षष्ठोऽध्यायः ऋषिरुवाच इति तासां स्वशक्तीनां सतीनामसमेत्य सः प्रसुप्तलोकतन्त्राणाम् निशाम्य गतिमीश्वरः कालसंज्ञाम् तदा देवीम् बिभ्रच्छक्तिमुरुक्रमः त्रयोविंशतितत्त्वानाम् गणम् युगपदाविशत् सोऽनुक्रमिष्टो भगवश्चेष्टारूपेण तम् गणम् भिन्नम् संयोजयामास सुप्तम् कर्म प्रबोधयन् प्रबुद्धकर्मादैवेन त्रयोविंशतिको गणः प्रेरितो जनयस्त्वाभिर्मात्राभिरधिपूरुषम् परेण विशता स्वस्मिन्मात्रया विश्वसृग्गणः चुक्षोभान्योन्यमासाद्य यस्मिल्लोकाश्चराचराः हिरण्मयः स पुरुषः सहस्रपरिवत्सरान् आण्डकोश उवासाप्सु सर्वसत्त्वोपबृंहितः स वै विश्वसृजां गर्भो देवकर्मात्मशक्तिमान् विबभाजात्मनात्मान मकेधादशधा त्रिधा एष ह्यशेष सत्त्वानामात्मांश परमात्मनः आद्योऽवतारो यत्रासौ भूतग्रामो विभाव्यते साध्यात्म साधिदैवश्च साधिभूत इति त्रिधा विराट् प्राणो दशविध एकधार्हृदयेन च स्मरन् विश्वसृजामीशो विज्ञापितमधोक्षजः विराजमतपस्वेन तेजसैषां विवृत्तये अथ तस्याभितप्तस्य कतिचायतनानिह निरभिद्यन्तदेवानाम् तानि मे गदतशृणु तस्याग्निरास्यम् निर्भिन्नम् लोकपालो विशत्पदम् वाचा स्वंशेन वक्तव्यम् ययासौ प्रतिपद्यते निर्भिन्नम् तानुवरुणो लोकपालो विशद्धरेः जिह्वयांशेन च रसम् ययासौ प्रतिपद्यते निर्भिन्ने अश्विनौ नासे विष्णोराविशतां पदम् घ्राणेनांशेन गन्धस्य प्रतिपत्तिर्यतो भवेत् निर्भिन्ने अक्षिणी त्वष्टा लोकपालो विशद्विभोः चक्षुषांशेन रूपाणाम् प्रतिपत्तिर्यतो भवेत् निर्भिन्नान्यस्य चर्माणि लोकपालो निलो विशत् प्राणेनांशेन संस्पर्शम् येनासौ प्रतिपद्यते कर्णावस्य विनिर्भिन्नौ धिष्ण्यम् स्वम् विविशुर्दिशः श्रोत्रेणांशेन
शब्दस्य सिद्धिं येन प्रपद्यते त्वचमस्य विनिर्भिन्नाम् विविशुर्धिष्णमोषधीः अंशेन रोमभिः कण्डुम् यैरयसौ प्रतिपद्यते मेढ्रम् तस्य विनिर्भिन्नम् स्वधिष्ण्यम् क उपाविशत् रेतसंशेन येनासावानन्दम् प्रतिपद्यते गुदम् पुंसो विनिर्भिन्नम् मित्रो लोकेश आविशत् पायुनांशेन येनासौ विसर्गम् प्रतिपद्यते हस्तावस्य विनिर्भिन्नाविन्द्र स्वरपतिराविशत् वार्तयांशेन पुरुषो यया वृत्तिम् प्रपद्यते पादावस्य विनिर्भिन्नौ लोकेशो विष्णुराविशत् गत्या स्वांशेन पुरुषो यया प्राप्यम् प्रपद्यते बुद्धिम् चास्य विनिर्भिन्नाम् वागीशोधिष्ण्यमाविशत् बोधेनांशेन बोद्धव्य प्रतिपत्तिर्यतो भवेत् हृदयम् चास्य निर्भिन्नम् चन्द्रमाधिष्ण्यमाविशत् मनसांशेन येनासौ विक्रियाम् प्रतिपद्यते आत्मानम् चास्य निर्भिन्नमभिमानो विशत्पदम् कर्मणांशेन येनासौ कर्तव्यम् प्रतिपद्यते सत्त्वम् चास्य विनिर्भिन्नम् महान्धिष्ण्यमुपाविशत् चित्तेनांशेन येनासौ विज्ञानम् प्रतिपद्यते शीर्ष्णोऽस्य द्यौर्धरापद्भ्याम् खम् नाभेरुदपद्यत गुणानाम् वृत्तयो येषु प्रतीयन्ते सुरादयः आत्यन्तिकेन सत्त्वेन दिवम् देवाः प्रपेदिरे धराम् रजस्वभावेन पणयो ये च ताननु तारतीयेन स्वभावेन भगवन्नामाभिमार्षिताः उभयोरन्तरम् व्योम ये रुद्रपार्षदाम् गणाः मुखतोर्वर्तत ब्रह्म पुरुषस्य कुरुद्वः यस्तून्मुखत्वाद्वर्णानाम् मुख्योऽभूद्ब्राह्मणो गुरुः बाहुभ्यो वर्तत क्षत्रम् क्षत्रियस्तदनुव्रतः यो जातस्त्रायते वर्णान् पौरुषः कण्टकक्षतात् विशो वर्तन्त तस्योर्वोर्लोकवृत्तिकरिर्विभोः वैश्यस्तद्दुद्भवो वार्ताम् नृणाम् यः समवर्तयत् पद्भ्याम् भगवतो जज्ञे शुश्रूषाधर्मसिद्धये तस्याम् जातः पुरा शूद्रो यद्वृत्त्या तुष्यते हरिः एते वर्णा स्वधर्मेण यजन्ति स्वगुरुम् हरिम् श्रद्धयात्मविशुद्ध्यर्थम् यज्जाता सह वृत्तिभिः एतत्क्षत्तर्भगवतो दैवकर्मात्मरूपिणः
कश्रद्धध्यादुपाकर्तुम् योगमायाबलोदयम् अथापि कीर्तयान्म्यङ्ग यथा मति यथा श्रुतम् कीर्तिम् हरे स्वाम् सत्कर्तुम् गिरमन्याभिधासतीम् एकान्तलाभम् वचसोऽनुपुंसाम् सुश्लोकमौलैर्गुणवादमाहुः श्रुतेश विद्वद्भिरुपाकृतायाम् कथासुधायामुपसम्प्रयोगम् आत्मनो वसितो वत्स महिमा कविना दिना संवत्सरसहस्रान्ते धिया योगविपक्वया अतो भगवतो माया मायिनामपि मोहिनी यस्त्वयं चात्मवर्तात्मा न वेद किमुता परे यतो प्राप्य न्यवर्तन्तो वाचश्च मनसा सह अहं चान्यः इमे देवास्तस्मै भगवते नमः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे षष्ठोऽध्यायः श्रीकृष्णार्पणमस्तु हरये नमः हरये नमः हरये नमः